श्रीगणेशाय नमः। अथ श्री मृतसञ्जीवन स्तोत्रकवच। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनाभिधां। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षोगणनिसेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राण नायकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्व विद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं। श्रावयेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् 28वारकं युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यम् इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभं। श्री साम्ब सदाशिवार्पणमस्तु। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनाभिधां। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षोगणनिसेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राण नायकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्व विद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावयेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् 28वारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यं इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभां। श्री साम्ब सदाशिवार्पणमस्तु। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनाभिधां। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः। मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः। सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिसेवितः। रक्षोरूपी महेशो मां नैऋत्यां नित्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः। वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राण नायकः सर्वदा गतिः। वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः। सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्व विद्यानमधिनायकः। ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावयेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् 28वारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यं इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभा। श्री साम्ब सदाशिवार्पणमस्तु। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्याद् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनाभिधां। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षोगणनिसेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राण नायकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्व विद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावयेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् 28वारकं युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यम् इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभं। श्री साम्ब सदाशिवार्पणमस्तु। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनाभिधां। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षोगणनिसेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राण नायकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्व विद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरू पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावयेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् 28वारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यं इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभं। श्री साम्ब सदाशिवार्पणमस्तु। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनाभिधं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः। मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः। सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षोगणनिसेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः। वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राण नायकः सर्वदा गतिः। वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः। सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्व विद्यानमधिनायकः। ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावयेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् 28वारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यं इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभं। श्री साम्ब सदाशिवार्पणमस्तु। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनाभिधां समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षोगणनिसेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राण नायकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्व विद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावयेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् 28वारकं युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यम् इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभं। श्री साम्ब सदाशिवार्पणमस्तु। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनाभिधां। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षोगणनिसेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राण नायकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्व विद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरू पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावयेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् 28वारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यं इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभं। श्री साम्ब सदाशिवार्पणमस्तु। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनाभिधां। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः। मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः। सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिसेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः। वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राण नायकः सर्वदा गतिः। वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः। सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्व विद्यानमधिनायकः। ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावयेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् 28वारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यम् इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभं। श्री साम्ब सदाशिवार्पणमस्तु। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्याद् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनाभिधां। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षोगणनिसेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राण नायकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्व विद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावयेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् 28वारकं युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यम् इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभं। श्री साम्ब सदाशिवार्पणमस्तु। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनाभिधं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षोगणनिसेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राण नायकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्व विद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु। त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरू पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावयेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् 28वारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यं इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभं। श्री साम्ब सदाशिवार्पणमस्तु।